सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यं तत्स्वच्छत्वाद् यदच्चादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहेते सत्वं यत्तत्पराभ्यां सत्वं यत्तत्पराभ्यां सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् अपरिकलनतो निर्मलं तेन तावद् अपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्ते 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 वपुरिति बहुशः वपुरिति बहुशः वपुरिति बहुशः श्रूयते व्यासवाक्यं श्रूयते व्यासवाक्यं श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद् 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 यदच्चादितपरसुख चिद्गर्भनिर्भासरूपं यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते तस्मिन् धन्या रमन्ते तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद् यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं तत्स्वच्छत्वाद् यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं तत्स्वच्छत्वाद् यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद् यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सत्वं यत्तत्पराभ्याम् अपरिकलनतो
निर्मलन्ते न तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तस्वच्चत्वाद् यदच्चादित परसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलन्ते न तावद् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तस्वच्चत्वाद् यदच्चादितपरसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते श्रीहरये नमः।